CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 49। पञ्चमः पाठः। पृष्ठस्य उपरितः दक्षिणकोणे एकं QR कोड् अस्ति। QR कोड् मध्ये पाठस्य विषये अतिरिक्तसामग्रीं प्राप्तुं शक्नुमः। अस्मिन् पृष्ठे महाभारतस्य चित्रं दृश्यते। चित्रे भगवद्गीतायाः युद्धक्षेत्रस्य एकं महत्त्वपूर्णं दृश्यमस्ति। अत्र भगवान् श्रीकृष्णः उत्थाय तिष्ठति। सः अर्जुनम् उपदेशं ददाति। अत्र एकः रथः अपि अस्ति। पाठस्य नाम गीता सुगीता कर्तव्या इति अस्ति। कुरुक्षेत्रे श्रीगीताजयन्ती महोत्सवः आचरितः। तत्र बहवः जनाः अगच्छन्। रमेशः अपि स्वजनकेन सह तत्र गतवान्। कथावाचकः गीतायाः विषये वर्णयति स्म। अत्र एकः श्लोकः अस्ति। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःसृता। इदं श्रुत्वा रमेशः पितरम् अपृच्छत्, पितः गीता का? कथं सुगीता कर्तव्या? पिता उत्तरं ददाति, पुत्र, बहुभ्यः वर्षेभ्यः पूर्वं कुरुक्षेत्रे कौरवाणां पाण्डवानां च मध्ये सङ्ग्रामः अभवत्। तस्मिन् युद्धे स्वबान्धवान् दृष्ट्वा अर्जुनः युद्धं कर्तुं न इच्छति स्म। तदा भगवान् श्रीकृष्णः युद्धपराङ्गमुखम् अर्जुनं कर्तव्ये पालनार्थम् उपदिष्टवान्। श्रीकृष्णस्य उपदेशः एव श्रीमद्भगवद्गीता अस्ति। गीतायाम् अमृततुल्याः उपदेशाः सन्ति। पृष्ठसङ्ख्या 50। रमेशः पृच्छति, तर्हि सुगीता कर्तव्या इत्यस्य कः आशयः? पिता उत्तरं ददाति, अस्य आशयः अस्ति यत् गीतायाः अभ्यासः सम्यक् रूपेण करणीयः। गीता उत्तमभावेन पठितव्या। कार्यक्षेत्रे जीवनक्षेत्रे च गीतायाः उपदेशाः अनुपालनीयाः। अस्मिन् पाठे वयं श्रीमद्भगवद्गीतायाः काश्चन श्लोकान् पठामः। वयं श्लोकान् मिलित्वा गायामः अपि। प्रथमः श्लोकः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। पदच्छेदः। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधि मुनिः उच्यते। अन्वयः। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीत राग भयक्रोधः मुनिः स्थितधिः कोष्टक मध्ये इति उच्यते। भावार्थः। यह मनुष्यः आपातकालेषु उद्वेगं न अनुभवति। यः सुखप्राप्तये अपि निष्प्रियः कोष्टक मध्ये इच्छारहितः भवति। यह इच्छा आसक्तिः भयः क्रोधः इत्येतेभ्यः मुक्तः भवति। सः मौनी पुरुषः स्थितप्रज्ञः भवति। द्वितीयः श्लोकः। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। पदच्छेदः। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। अन्वयः। क्रोधात् सम्मोहः भवति। सम्मोहात् स्मृतिविभ्रमः
कोष्टक मध्ये भवति। स्मृतिभ्रंशात् बुद्धिनाशः कोष्टक मध्ये भवति। बुद्धिनाशात् कोष्टक मध्ये जनः प्रणश्यति। भावार्थः मानवस्य यदा क्रोधः भवति तदा क्रोधात् अविवेकः उत्पद्यते। अविवेकात् आत्मानं विस्मरति। किं योग्यं किंच अयोग्यम् इति अविचिन्त्य क्रोधात् व्यामोहं प्राप्नोति। यदा अधिका व्यामोहः भवति तदा मनुष्यस्य स्मृतिः निष्क्रिया नष्टा च भवति। स्मृतेः नाशात् बुद्धिः नश्यति। बुद्धेः नाशात् सः मनुष्यः विनाशं प्राप्नोति। पृष्ठ संख्या 51। अस्मिन् पृष्ठे 4 दृश्यानि सन्ति। प्रथमदृश्ये एकः वृक्षः अस्ति। इदं चित्रं गुरुशिष्यपरम्परायाः सुन्दरं दृष्टान्तं दर्शयति। चित्रे एकः गुरुः एकस्मै शिष्याय वृक्षस्य अधः उपदिशति। शिष्यः विनयेन भूमोपविष्टः ज्ञानं प्राप्नोति। द्वितीये दृश्ये सः एव बालकः अस्ति, सः एव गुरुः अस्ति, सः बालकः गुरुं प्रणमति। तृतीये दृश्ये विद्यालयस्य कक्षायाः चित्रमस्ति। अत्र एकः शिक्षकः छात्रान् पाठयति। सर्वे छात्राः एकाग्रचित्ताः सन्ति। अत्र एका बालिका उत्थाय तिष्ठति। सा प्रश्नं पृच्छति। चतुर्थदृश्ये अत्र कार्यालयस्य दृश्यमस्ति। अत्र एकः पुरुषः आसन्दे उपविश्य लेखनं करोति। तस्य पुरतः एकं मेजं वर्तते यत्र पुस्तकानि सन्ति। एकः हरितपादपः अपि तत्र शोभते। तृतीयः श्लोकः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। पदच्छेदः तद् विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। अन्वयः तद् प्रणिपातेन सेवया परिप्रश्नेन विद्धि ते तत्त्वदर्शिनः ज्ञानिनः ज्ञानम् उपदेक्ष्यन्ति। भावार्थः भगवान् श्रीकृष्णः अर्जुनम् उपदिशति, हे अर्जुन, भवान् गुरोः समीपं गत्वा यथार्थज्ञानं प्राप्तुं प्रयासं करोतु। भवान् विनीतः जिज्ञासु च भूत्वा गुरोः सेवां करोतु। तत्त्वज्ञानी गुरुः भवते ज्ञानं प्रदास्यति। यतः ये सत्यस्य दर्शनं कृतवन्तः ते एव यथार्थज्ञानिनः भवन्ति। पृष्ठ संख्या 52। चतुर्थः श्लोकः श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। पदच्छेदः श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति। अन्वयः संयतेन्द्रियः तत्परः श्रद्धावान् कोष्टक मध्ये मनुष्यः ज्ञानं लभते। तथा ज्ञानं लब्ध्वा कोष्टक मध्ये सः अचिरेण परां शान्तिम् अधिगच्छति। भावार्थः यह श्रद्धालु मनुष्यः दिव्यज्ञानं प्राप्तुं निरन्तं प्रयासं करोति। तथैव यः मनुष्यः इन्द्रियाणि स्ववशे कृतवान् सः मनुष्यः दिव्यज्ञानं प्राप्स्यति। तादृशं दिव्यं ज्ञानं प्राप्य सः पुरुषः जीवने अनन्तम् आनन्दं प्राप्नोति। पंचमः श्लोकः अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः
सुखक्षमी पदच्छेदः अद्वेष्टा सर्वभूतानां मैत्रः करुणः एव च निर्ममः निरहङ्कारः समदुःख सुखः क्षमी। अन्वयः कोष्टक मध्ये यः सर्वभूतानाम् अद्वेष्टा मैत्रः च करुणम् एव निर्ममः निरहङ्कारः समदुःख सुखक्षमी कोष्टक मध्ये अस्ति सः एव मम प्रियः भवति। भावार्थः हे अर्जुन, यः कस्यामपि परिस्थितौ विचलितः न भवति, यः ईर्ष्यारहितः समस्तप्राणिनां कृते मित्रभावयुतः दयालु च भवति, यः ममत्वरहितः अहङ्कारविहीनः सुखदुःखेषु समभावयुतः क्षमाशीलः च भवति, तादृशः पुरुषः भगवतः अत्यन्तं प्रियः भक्तः भवति। पृष्ठसङ्ख्या 53 षष्ठः श्लोकः। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनोबुद्धिर्यो मद्भक्तः स मे प्रियः। पदच्छेदः सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयि अर्पितमनोबुद्धिः यः मद्भक्तः सः मे प्रियः। अन्वयः यह योगी सततं संतुष्टः यतात्मा दृढनिश्चयः मयि कोष्टक मध्ये च अर्पितमनोबुद्धिः कोष्टक मध्ये भवति सः मद्भक्तः मे प्रियः कोष्टक मध्ये भवति। भावार्थः हे पार्थ, यह निरन्तरं सन्तुष्टः भवति, अर्थात् कस्यापि वस्तुनः अभावात् कदापि असन्तुष्टः न भवति। यह मनः इन्द्रियाणि च विजित्य संयमी भवति, यः स्वबुद्ध्या परमेश्वरस्य स्वरूपं स्थिरीकरोति, यश्च मनः बुद्धिं च ईश्वरे समर्पयति, सः मनुष्यः मम अतीव प्रियतमः भक्तः भवति। सप्तमः श्लोकः। यस्मान्नोद्विजते लोकः लोकानोद्विजते च यः हर्षामर्ष भयोद्वेगैर्मुक्तो यः स च मे प्रियः। पदच्छेदः यस्मात् न उद्विजते लोकः लोकात् न उद्विजते च यः हर्ष अमर्ष भय उद्वेगैः मुक्तः यः सः च मे प्रियः। अन्वयः यस्मात् लोकः न उद्विजते यः च लोकात् न उद्विजते यः च हर्ष अमर्ष भय उद्वेगैः मुक्तः सः मे प्रियः कोष्टक मध्ये भवति। भावार्थः हे अर्जुन, यस्मात् मनुष्यात् कोऽपि मनुष्यः प्राणी वा उद्विग्नः न भवति, यश्च मनुष्यः अन्यस्मात् जानात् प्राणिनः वा उद्विग्नः न भवति, यश्च हर्षेण ईर्ष्या भीत्या चिन्तया च रहितः भवति, सः मम अतीव प्रियः भक्तः भवति। पृष्ठसङ्ख्या 54 अस्मिन् पृष्ठे आपणस्य दृश्यमस्ति। अत्र बहवः जनाः आपणम् आगच्छन्ति, क्रयविक्रयं कुर्वन्ति च। विभिन्नवस्तूनि यथा फलानि शाकानि पुष्पाणि च विक्रीयन्ते। केचन विक्रेतारः स्वपण्यं स्थापयन्ति, अन्ये च ग्राहकैः सह सम्भाषन्ते। अत्र
एकः वृक्षः अपि दृश्यते। अष्टमः श्लोकः। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। पदच्छेदः। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं च एव वाङ्मयं तपः उच्यते। अन्वयः। यद् वाक्यम् अनुद्वेगकरं सत्यं प्रियहितं च कोष्ठक मध्ये तथा स्वाध्यायाभ्यसनं च एव वाङ्मयं तपः उच्यते। भावार्थः। यत् अनुद्वेगकरं कोष्ठक मध्ये भाषणम् उद्वेगं न जनयेत्। सत्यं प्रियकरं हितकरं च भाषणं स्यात् तत् वाङ्मयं तपः इति कथ्यते। शास्त्रादीनां स्वाध्यायः तेषाम् अभ्यासः च वाचिकं तपः कथ्यते। तथा स्वाध्यायः अभ्यासश्चापि यथाविधि वाङ्मयं तपः इति उच्यते। अतः विद्यार्थिभिः स्मरणीयं यत् अत्र एकः श्लोकः अस्ति। प्रिये वाक्ये प्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचनेन का दरिद्रता। पृष्ठसङ्ख्या 55। अस्मिन् पृष्ठे 5 स्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकम् अस्ति शब्दः, द्वितीयस्तम्भः अर्थः, तृतीयस्तम्भः हिन्दी, चतुर्थस्तम्भः इंग्लिश, पंचमस्तम्भः मातृभाषया अर्थं लिखत। शब्दः महोत्सवः, अर्थः पर्व, हिंदी त्योहार, इंग्लिश फेस्टिवल, मातृभाषया अर्थं लिखत। अत्र स्तम्भः रिक्तः अस्ति। अयं स्तम्भः छात्रैः स्वयं पूरणीयः। शब्दः कथावाचकः, अर्थः उपन्यासकः, हिंदी कथावाचक, इंग्लिश द नरेटर / द प्रोपोनेंट, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः सुगीता, अर्थः गानमयी, हिंदी अच्छी तरह से गाई जाने वाली, इंग्लिश मेलोडियस सॉन्ग, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः युद्धपराङ्गमुखम्, अर्थः युद्धविमुखं, हिंदी युद्धविमुख, इंग्लिश द वॉर अवर्स, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अमृततुल्याः, अर्थः अमृतेन सदृशाः, अति महत्वपूर्णाः, हिंदी अमृत के समान, इंग्लिश लाइक नेक्टर, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अनुद्विग्नमनाः, अर्थः यस्य मनः विचलितं न भवति, हिंदी अविचलित मन वाला, इंग्लिश पर्सन ऑफ ट्रैंक्विल माइंड, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः विगतस्प्रियः, अर्थः अनुरागरहितः, हिंदी आसक्तिरहित, इंग्लिश डिटैच्ड, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः वीत राग भय क्रोधः, अर्थः वीतः रागः भयं क्रोधः यस्य, हिंदी वासना भय और क्रोध से रहित, इंग्लिश फ्री फ्रॉम अटैचमेंट फियर एंड एंगर, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः स्थितधि, अर्थः स्थिरमतिमान, हिंदी स्थिर मन वाला, इंग्लिश स्टडी माइंडेड, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः मुनिः, अर्थः यतिः, हिंदी तपस्वी, इंग्लिश द सेज, मातृभाषया अर्थं लिखत। रिक्तस्थानम्।
शब्दः सम्मोहः। अर्थः किम कर्तव्य विमूढ़ता। हिंदी कर्तव्य अकर्तव्य का अविवेक। इंग्लिश डिल्यूजन। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः स्मृतिविभ्रमः। अर्थः स्मृतिनाशः। हिंदी स्मरण शक्ति का नाश होना। इंग्लिश लॉस स्लैश फेलियर ऑफ मेमोरी। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः श्रद्धावान। अर्थः श्रद्धालुः। हिंदी श्रद्धा से युक्त। इंग्लिश डिवोटेड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः संयतेन्द्रियः। अर्थः इंद्रिय संयमी। हिंदी संयमित इंद्रियों वाला। इंग्लिश वन हु हैज कंट्रोल्ड हिज सेंसेस। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः प्रणिपातेन। अर्थः नमस्कारेण। हिंदी प्रणाम के द्वारा। इंग्लिश बाय बॉविंग डाउन स्लैश बाय सैल्यूटेशन। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः परिप्रश्नेन। अर्थः पुनः पुनः प्रश्नकरणेन। हिंदी प्रश्नों के द्वारा। इंग्लिश बाय क्वेश्चनिंग इन ब्रैकेट विद ह्यूमिलिटी। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः उपदेक्ष्यन्ति। अर्थः उपदेशं प्रदास्यन्ति। हिंदी उपदेश देंगे। इंग्लिश दे विल प्रीच। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः तत्त्वदर्शिनः। अर्थः दार्शनिकाः। हिंदी तत्वज्ञानी। इंग्लिश दोज हु हैव रियलाइज्ड द ट्रुथ। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। पृष्ठ संख्या 55। शब्दः विद्धि। अर्थः जानीहि। हिंदी तुम जानो। इंग्लिश इन ब्रैकेट लेट यू नो। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अद्वेष्टा। अर्थः द्वेषरहितः। हिंदी द्वेष न करने वाला। इंग्लिश वन हु नेवर हेट्स। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः सर्वभूतानां। अर्थः सर्वेषां प्राणिनां। हिंदी सभी प्राणियों का। इंग्लिश ऑफ ऑल बीइंग्स। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः मैत्रः। अर्थः मैत्रीपूर्णः। हिंदी मित्रता के भाव वाला। इंग्लिश फ्रेंडली। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः करुणः। अर्थः दयार्द्रचित्तः। हिंदी करुणावान। इंग्लिश कंपैशनेट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः निर्ममः। अर्थः ममत्व भावना रहितः। हिंदी ममत्वकर भावना से विहीन। इंग्लिश फ्री फ्रॉम द सेंसेस ऑफ माइंड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः निरहंकारः। अर्थः गर्वहीनः। हिंदी अहंकार रहित। इंग्लिश ईगोलेस। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः समदुःख सुखः। अर्थः दुःखेषु सुखेषु च समान भावशीलः। हिंदी सुख और दुख में समान भाव वाला। इंग्लिश सेम इन पेन एंड प्लेजर। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः क्षमी। अर्थः क्षमावान। हिंदी क्षमाशील। इंग्लिश एंडाउड फॉर बेरेंस। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः उद्विजते। अर्थः उद्वेगं गच्छति। हिंदी उद्विग्न होता है। इंग्लिश एजिटेटेड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः लोकः। अर्थः जगत। हिंदी संसार। इंग्लिश
द वर्ल्ड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः हर्षामर्षभयोद्वेगैः। अर्थः आह्लाद, क्रोध, भय, चिंतादिभिः। हिंदी हर्ष, क्रोध, भय और चिंताओं से। इंग्लिश फ्रॉम जॉय, इम्पेशंस, फियर एंड एंजाइटी। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः यतात्मा। अर्थः संयमी। हिंदी यति, जिसने इंद्रियों को अपने नियंत्रण में कर लिया है। इंग्लिश सेल्फ रेस्ट्रेंड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः दृढ़निश्चयः। अर्थः दृढ़ः निश्चयः यस्य सः। हिंदी दृढ़ निश्चय वाला। इंग्लिश फॉर्मली रेजुलेट स्लैश डिटरमाइंड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अर्पित मनोबुद्धिः। अर्थः अर्पितं मनः बुद्धिः च येन सह। हिंदी मन और बुद्धि को अर्पित करने वाला। इंग्लिश वन हु हैज ऑफर्ड हिज माइंड एंड इंटेलेक्ट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अनुद्वेगकरम्। अर्थः न उद्वेगकरम्। हिंदी व्याकुलता न करने वाला। इंग्लिश अनऑफेंडिंग स्लैश नॉन एजिटेटिंग। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अभ्यसनम्। अर्थः अभ्यासः। हिंदी अभ्यास। इंग्लिश प्रैक्टिस। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः वाङ्मयम्। अर्थः वाचिकम्। हिंदी वाचिक। इंग्लिश वर्बल पेनेंस। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। पृष्ठ संख्या 57। अत्र इदम् अवधेयम्। आधारे सप्तमी विभक्तेः प्रयोगः भवति। यथा उत्पीठिकायां पुस्तकम् अस्ति। दुःखेषु अनुद्विग्नमनाः भवेत्, सुखेषु विगतस्प्रियः भवेत्। उत्पत्ति अर्थे कारणार्थे वा पंचमी विभक्तेः प्रयोगः भवति। यथा क्रोधात् सम्मोहः भवति, सम्मोहात् स्मृतिविभ्रमः भवति, स्मृतिभ्रंशात् बुद्धिनाशः भवति। अभ्यासात् जायते सिद्धिः। प्रथमः प्रश्नः अधोलिखितानां प्रश्नानाम् एकपदेन उत्तरं लिखत। क श्रद्धावान् जनः किं लभते। रिक्तस्थानम्। ख कस्मात् सम्मोहः जायते। रिक्तस्थानम्। ग सम्मोहात् किं जायते। रिक्तस्थानम्। घ अर्जुनाय गीतां कः उपदिष्टवान्। रिक्तस्थानम्। ग हर्षामर्ष भयोद्वेगैः मुक्तः नरः कस्य प्रियः भवति। रिक्तस्थानम्। द्वितीयः प्रश्नः पूर्णवाक्येन उत्तरं लिखत। क कीदृशं वाक्यं वाङ्मयं तपः उच्यते। रिक्तस्थानम्। ख कीदृशः जनः स्थितधिः उच्यते। रिक्तस्थानम्। ग जनः कथं प्रणश्यति। रिक्तस्थानम्। घ जनः कथम् उत्तमां शान्तिं प्राप्नोति। रिक्तस्थानम्। ग उपदेशप्राप्तये त्रयः उपायाः के भवन्ति। रिक्तस्थानम्। पृष्ठ संख्या 58। तृतीयः प्रश्नः कोष्ठके दत्तानि पदानि उपयुज्य वाक्यानि रचयत। अत्र पीतपट्टिकायां पदानि सन्ति। सेवया, स्मृतिविभ्रमः, योगी, वाङ्मयम्, स्तधि। क अनुद्वेगकरं सत्यं प्रियहितं च वाक्यं। रिक्तस्थानं तपः उच्यते। ख सततं सन्तुष्टः दृढनिश्चयः च। रिक्तस्थानं भवति। ग अनुद्विग्नमनाः मुनिः। रिक्तस्थानम् उच्यते। घ तद् आत्मज्ञानं प्रणिपातेन परिप्रश्नेन। रिक्तस्थानं च विद्धि। ग सम्मोहात् रिक्तस्थानं भवति। चतुर्थः प्रश्नः अधोलिखितानि पदानि उपयुज्य
वाक्यानि रचयेत। क उच्यते रिक्तस्थानं। ख च रिक्तस्थानं। ग न रिक्तस्थानं। घ लब्ध्वा रिक्तस्थानं। ङ कुर्यात् रिक्तस्थानं। पंचमः प्रश्नः। पाठानुसारं समुचितेन पदेन श्लोकं पूरयत। क श्रद्धावान् लभते ज्ञानं तत्परः। रिक्तस्थानं। ख रिक्तस्थानं चैव वाङ्मयं तप उच्यते। ग सन्तुष्टः सततं योगी यतात्मा। रिक्तस्थानं। घ रिक्तस्थानं भवति सम्मोहात् स्मृतिविभ्रमः। ग तद्विद्धि रिक्तस्थानं परिप्रश्नेन सेवया। षष्ठः प्रश्नः। उदाहरणानुसारं पदानि स्त्रीलिङ्गे परिवर्तयत। उदाहरणं श्रद्धावान्। अस्य प्रश्नस्य अत्र उत्तरं लिखितं। श्रद्धावती, बुद्धिमान्, बुद्धिमती। पृष्ठसङ्ख्या 49। क गुणवान्। रिक्तस्थानं। ख आयुष्मान्। रिक्तस्थानं। ग क्षमावान्। रिक्तस्थानं। घ ज्ञानवान्। रिक्तस्थानं। ग श्रीमान्। रिक्तस्थानं। सप्तमः प्रश्नः। समुचितेन पदेन सह स्तम्भौ मेलयत। अ क सर्वभूतानां। ख अनुद्विग्नमनाः। ग स्थितधि। घ परिप्रश्नेन। ग संयतेन्द्रियः। इ पुनः पुनः प्रश्नकरणेन। स्थिरमतिमान्। इन्द्रियसंयमी। यस्य मनः विचलितं न भवति। सर्वेषां प्राणिनाम्। अष्टमः प्रश्नः। श्रीमद्भगवद्गीतायाः विषये पञ्चवाक्यानि लिखत। क रिक्तस्थानं। ख रिक्तस्थानं। ग रिक्तस्थानं। घ रिक्तस्थानं। ङ रिक्तस्थानं। योग्यताविस्तरः। श्रीमद्भगवद्गीता भगवतः श्रीकृष्णस्य अर्जुनाय प्रदत्तानां जीवनमूल्यसम्बद्धानाम् उपदेशानां संकलनात्मकः ग्रन्थः अस्ति। श्रीमद्भगवद्गीता। महर्षि वेदव्यासः महाभारतस्य भीष्मपर्वणि श्रीमद्भगवद्गीतां वर्णितवान्। गीतायाम् 18 अध्यायाः 700 श्लोकाः च सन्ति। पृष्ठसङ्ख्या 60। प्रथमः अर्जुनविषादयोगः। कोष्टकमध्ये सैन्यनिरीक्षणम्। द्वितीयः साङ्ख्ययोगः। कोष्टकमध्ये गीतायाः सारः। तृतीयः कर्मयोगः। कोष्टकमध्ये कर्मणः महत्त्वम्। चतुर्थः ज्ञानकर्म संन्यासयोगः। कोष्टकमध्ये दिव्यज्ञानम्। पञ्चमः कर्मसन्न्यासयोगः। कोष्टकमध्ये कर्मवैराग्ययोगः। षष्ठः आत्मसंयमयोगः। कोष्टकमध्ये ध्यानयोगः। सप्तमः ज्ञानविज्ञानयोगः। कोष्टकमध्ये भगवद्ज्ञानस्य प्राप्तिः। अष्टमः अक्षरब्रह्मयोगः। कोष्टकमध्ये भगवतः प्राप्तिः। नवमः राजविद्या राजगुह्ययोगः। कोष्टकमध्ये परमं गुप्तं ज्ञानम्। दशमः विभूतियोगः। कोष्टकमध्ये भगवतः ऐश्वर्यम्। एकादशः विश्वरूपदर्शनयोगः। कोष्टकमध्ये विश्वरूपस्य दर्शनम्। द्वादश भक्तियोगः। कोष्टकमध्ये भक्तिभावज्ञानम्। त्रयोदशः क्षेत्रक्षेत्रज्ञविभागयोगः। कोष्टकमध्ये प्रकृतेः पुरुषस्य चेतनायाः च ज्ञानम्। चतुर्दशः गुणत्रयविभागयोगः। पञ्चदशः पुरुषोत्तमयोगः। कोष्टकमध्ये विश्वस्य केन्द्ररूपेण ब्रह्मणः वर्णनम्। षोडशः दैवासुरसमद्विभागयोगः। कोष्टकमध्ये दैवी आसुरी स्वभावानां वर्णनम्। सप्तदशः श्रद्धात्रयविभागयोगः। कोष्टकमध्ये
श्रद्धायाः विभागानां वर्णनम् 18 मोक्षसन्न्यासयोगः कोष्टकमध्ये उपसंहारः सन्न्याससिद्धिवर्णनं सरसं गायामः भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सग्रीदपि येन मुरारीसमर्चा तस्य यमः किं कुरुते चर्चां कर्तव्यदीक्षां च समत्वशिक्षां ज्ञानस्य भिक्षां शरणागतिं च ददाति गीता करुणार्धभूता कृष्णेन दत्ता जगतां हिताय। परियोजनाकार्यं प्रथमः कक्षायां श्रीमद्भगवद्गीतानुगुणं स्थितधि इति विषयमधिकृत्य मम जीवनलक्ष्यम् इत्यस्मिन् विषये परिचर्चां स्थापयतु। द्वितीयः विविधधर्माणां धर्मग्रन्थानां नामानि विलिख्य कस्यचित् एकस्य धर्मग्रन्थस्य विवरणं लिखत इति पञ्चमः पाठः समाप्तः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः सरस्वतीमिश्रा, ध्वन्याङ्कनं मोहम्मद फैजान खान, निर्माणसहयोगः विनीतकुमार शर्मा, निर्देशनं तथा निर्माणं विमलेश चौधरी एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।